आनन्दनिलयं वन्दे योगानन्दमुनीश्वरं प्रणव्याख्यं दिनमणिं योगीश्वरशिरोमणिं सद्वद्यैयाख्यमल्कं दक्षिष्यं गात्रायणं मुनिम् ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यमध्यगाम् वन्दे गुरुपरम्पराम् ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः अस्मद्गुरुभ्यो नमः श्री गुरुपादुकां पूजयामि नमः ॐ इष्टदेवता कुलदेवता ग्रामदेवता ग्रहदेवताभ्यो नमः इदं श्री वामदेवनाथं समेत अच्चम्मास्मदेवताभ्यो नमः ॐ तदेवं सूर्यं तदेवं ताराबलं चन्द्रबलं तदेवं विद्याबलं देवबलं तदेवं लक्ष्मीपदेः अम्बेयं स्मरामि इदं महाभारतानि देवतायै नमो नमः ॐ अस्य श्री महाभारताहि मन्त्रस्य धरणीमातामहिषिः ऋतुचन्द्रः महाभारताहि देवता क्लों बीजं ऐं शक्तिः ह्रीं कीलकं मम कार्यसिद्धये वाराहि देवी मन्त्रजपे सिद्धये मम कुलसन्तोषणार्थे जपे वियोगः ॐ